ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ವೈಶಾಖ ಕೃಷ್ಣ ಚತುರ್ಥಿಯಂದು ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿಯನ್ನು ಆಚರಿಸಲಾಗುತ್ತದೆ. ಇವತ್ತು ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ. ಈ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಶುಕ್ರವಾರದ ದಿನ ಬಂದಿದೆ. ಈ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿಯ ಇನ್ನೊಂದು ವಿಶೇಷತೆ ಅಂದ್ರೆ ಇವತ್ತು ಎರಡು ಅತಿ ಅದ್ಭುತ ಯೋಗಗಳಾದ ಸಿದ್ಧಿಯೋಗ ಹಾಗೂ ಸಾಧ್ಯಯೋಗಗಳು ಕೂಡ ಬಂದಿವೆ. ಶುಕ್ರವಾರದ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿಯ ಈ ದಿನ ನಾವು ಶ್ರೀ ಗಜಾನನ ದೇವರೇ ಹೇಳಿದ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಬಡತನದ ಸಮಸ್ಯೆ ದೂರವಾಗ್ತದೆ. ಹರ್ಷ ಅಂದರೆ ಸುಖ ಸಂತೋಷ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ವಾಂಛಿತ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ. ವಿಘ್ನ ಹಾಗೂ ಸಂಕಷ್ಟಗಳು ದೂರವಾಗ್ತವೆ ಮತ್ತು ದುಷ್ಟಶಕ್ತಿ ನಿಗ್ರಹವಾಗ್ತದೆ. ಸಿದ್ಧಿಯೋಗದಿಂದ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಕಾರ್ಯಸಿದ್ಧಿಯಾಗ್ತದೆ ಮತ್ತು ಸಾಧ್ಯಯೋಗದಿಂದ ಅಸಾಧ್ಯ ಎಂದು ಅನಿಸುವ ಇಚ್ಛೆಗಳು ಕೂಡ ಈಡೇರ್ತವೆ. ಇವತ್ತು ಬರೀ ಇದೊಂದು ಕೆಲಸವನ್ನು ಮಾಡಿದ್ರೆ ಲಕ್ಷ್ಮೀ ತಾಯಿ ಸದಾ ನಮ್ಮ ಮನೆಯಲ್ಲೇ ನೆಲೆಸ್ತಾರೆ ಹಾಗೂ ಹಣದ ಕೊರತೆ ಬರುವುದಿಲ್ಲ. ನಮಗೆಲ್ರಿಗೂ ಗೊತ್ತಿರುವ ಹಾಗೆ ಶ್ರೀ ಗಜಾನನ ದೇವರು ಶ್ರೀ ಲಕ್ಷ್ಮೀ ತಾಯಿಯ ದತ್ತು ಪುತ್ರರು. ಹಾಗಾಗಿ ಇವತ್ತು ತಪ್ಪದೆ ಶ್ರೀ ಗಜಾನನ ದೇವರಿಗೆ ಮತ್ತು ಶ್ರೀ ಲಕ್ಷ್ಮೀ ತಾಯಿಗೆ ಮಲ್ಲಿಗೆ ಹೂವು ಅಥವಾ ಸುಗಂಧಿತ ಹೂವು ಇಟ್ಟು ತುಪ್ಪದ ದೀಪ ಹಚ್ಚಿ ಪೂಜೆ ಮಾಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ವೃಷಭ ರಾಶಿ ಎಷ್ಟನೇ ರಾಶಿ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಎರಡನೇ ರಾಶಿ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವೈಭವಶ್ರೀ. ವೈಭವಶ್ರೀ ಅವರೇ, ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಗಣೇಶ ಚತುರ್ಥಿ ಅಂದು ಯಾವ ದೇವರನ್ನು ನೋಡಬಾರದು? ಎ ಸೂರ್ಯದೇವರು, ಬಿ ಚಂದ್ರದೇವರು, ಸಿ ಅಗ್ನಿದೇವರು, ಡಿ ಇಂದ್ರದೇವರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಗಂ ಗಣಪತಯೇ ನಮಃ, ಓಂ ಶ್ರೀ ಲಕ್ಷ್ಮಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ವರಂ ಭ್ರೂತಾ ಮಹಾಭಾಗಾ ದೇವಾಃ ಸರ್ಷಿಗಣಾಃ ಪರಂ ಗಜಾನನ ವಚಃ ಶ್ರುತ್ವಾ ಹರ್ಷಯುಕ್ತಾಃ ಸುರರ್ಷಯಃ ಸ್ತೋತ್ರೇಣ ಪ್ರೀತಿ ಸಂಯುಕ್ತಃ ಪರಂ ದಾಸ್ಯಾಮಿ ವಾಂಛಿತಂ. ವರಂ ಭ್ರೂತಾ ಮಹಾಭಾಗಾ ದೇವಾಃ ಸರ್ಷಿಗಣಾಃ ಪರಂ ಗಜಾನನ ವಚಃ ಶ್ರುತ್ವಾ ಹರ್ಷಯುಕ್ತಾಃ ಸುರರ್ಷಯಃ ಸ್ತೋತ್ರೇಣ ಪ್ರೀತಿ ಸಂಯುಕ್ತಃ ಪರಂ ದಾಸ್ಯಾಮಿ ವಾಂಛಿತಂ. ವರಂ ಭ್ರೂತಾ ಮಹಾಭಾಗಾ ದೇವಾಃ ಸರ್ಷಿಗಣಾಃ ಪರಂ ಗಜಾನನ ವಚಃ ಶ್ರುತ್ವಾ ಹರ್ಷಯುಕ್ತಾಃ ಸುರರ್ಷಯಃ ಸ್ತೋತ್ರೇಣ ಪ್ರೀತಿ ಸಂಯುಕ್ತಃ ಪರಂ ದಾಸ್ಯಾಮಿ ವಾಂಛಿತಂ. ವರಂ ಭ್ರೂತಾ ಮಹಾಭಾಗಾ ದೇವಾಃ ಸರ್ಷಿಗಣಾಃ ಪರಂ ಗಜಾನನ ವಚಃ ಶ್ರುತ್ವಾ ಹರ್ಷಯುಕ್ತಾಃ ಸುರರ್ಷಯಃ ಸ್ತೋತ್ರೇಣ ಪ್ರೀತಿ ಸಂಯುಕ್ತಃ ಪರಂ ದಾಸ್ಯಾಮಿ ವಾಂಛಿತಂ. ವರಂ ಭ್ರೂತಾ ಮಹಾಭಾಗಾ ದೇವಾಃ ಸರ್ಷಿಗಣಾಃ ಪರಂ ಗಜಾನನ ವಚಃ ಶ್ರುತ್ವಾ ಹರ್ಷಯುಕ್ತಾಃ ಸುರರ್ಷಯಃ ಸ್ತೋತ್ರೇಣ ಪ್ರೀತಿ ಸಂಯುಕ್ತಃ ಪರಂ ದಾಸ್ಯಾಮಿ ವಾಂಛಿತಂ. ವರಂ ಭ್ರೂತಾ ಮಹಾಭಾಗಾ ದೇವಾಃ ಸರ್ಷಿಗಣಾಃ ಪರಂ ಗಜಾನನ ವಚಃ ಶ್ರುತ್ವಾ ಹರ್ಷಯುಕ್ತಾಃ ಸುರರ್ಷಯಃ ಸ್ತೋತ್ರೇಣ ಪ್ರೀತಿ ಸಂಯುಕ್ತಃ ಪರಂ ದಾಸ್ಯಾಮಿ ವಾಂಛಿತಂ. ವರಂ ಭ್ರೂತಾ ಮಹಾಭಾಗಾ ದೇವಾಃ ಸರ್ಷಿಗಣಾಃ ಪರಂ ಗಜಾನನ ವಚಃ ಶ್ರುತ್ವಾ ಹರ್ಷಯುಕ್ತಾಃ ಸುರರ್ಷಯಃ ಸ್ತೋತ್ರೇಣ ಪ್ರೀತಿ ಸಂಯುಕ್ತಃ ಪರಂ ದಾಸ್ಯಾಮಿ ವಾಂಛಿತಂ. वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः। स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परं गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परम्। गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परम्। गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परम्। गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परम्। गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परम्। गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परम्। गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्। वरं भ्रूता महाभागा देवाः सर्षिगणाः परम्। गजाननवचः श्रुत्वा हर्षयुक्ताः सुरर्षयः स्तोत्रेण प्रीतिसंयुक्तः परं दास्यामि वाञ्छितम्।